न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टन्तो स्तनयोस्तदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यस्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यसुक्ता शरीरिणः अनाशीनो प्रमेयस्य तस्मद्युद्धस्य भारत येनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूय अजो नित्यशाश्वतोऽयं पुराणो नन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्।